ॐ मङ्गलाय नमः अथ मङ्गलो मङ्गलभूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकयः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः हरात्मजहुदु भूमौ भूतिदो भूमि नंदनह अंगार को य नश्चैव सर्वरूधा प्रहारकः वृष्टे कर्ता प्रहर्ता च सर्वकाम फलप्रदः एतानि कुज नामानि नित्यं श्रद्धया पठे रमन जायते तस्य धनं शीघ्रं वाप्नुयात् धरणी कांति विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं यस्तोत्रमङ्गारकश्यैतत् पठनीयं सदा नृभि न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषं ऋणमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपि नृत्यवहा भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददाशिसाम्राज्यं रुष्टो हरसितक्षणात् विरिञ्चिषक्रविष्णुना मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्रदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादश विश्लोकै यैस्तौति च धरासुतं महतीं श्रियमाप्नोति यपरो धनतोयवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनों महाकया सर्वकर्म विरोध कहा लोहितो लोहिताक्षस्चा सामगा नाम प्रपा करहा धारात्मजहु रोभुमु घूटिदो वृष्टे नंदना अंगार सर्वकामफलप्रदः एतानि क्वजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं वापुया धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् यस्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नतेसां न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषं ऋणमासु विनाशय ऋणरोगादिदारिद्र्यम् ये चान्येह्यपि नृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्यं भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तर्ष्णात् विरिञ्चिषक्रविष्णुना मनुष्याणां तु का कथा तेन त्वं सर्वसत्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशविश्लोकै यस्तौति च धरासुतं महतीं श्रियमाप्नोति यपरो धनु युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकयः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च साङ्गानात्रपाकरः धरात्मजगुडो भौमो भूतितो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः पृष्टे कर्तापहर्ता च सर्वकामफलप्रदः एतानि क्वजनामानि नित्यं यः श्रद्धया पठेत् रणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतम् समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं य पठनीयं सदा नृभि न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला ं नमामि ममाशेषं ऋणमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यत्यवहा भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रतुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यम् ृष्टो हरसितक्षणात् विरिञ्चिषक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्यदुःखेन शत्रूणां च भयात्ततः एवश वि श्लोकै यस्तौति च धरासुतं महतीं श्रियमाप्नोति यपरो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकयः सर्वकर्मविरोधकः लोहितो तो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुलोभौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरुधाप्रहारकः वृष्टे कर्ता परहर्ता च सर्वकामफलप्रदः एतानि नित्यं यास्तद्धया पठेत् न जायते तस्य धनं शीघ्रमवाप्नुया धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं य पठनीयं सदा न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषं ऋणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्येह्यपनृत्यवहा भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्यं भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चिषक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशवि श्लोकै यैस्तौति च धरासुतं महतीं श्रियमाप्नोति यपरो धनतो यवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धन प्रद स्थिरासनो महाकय सर्वर्म विरोधक लोहिता लोहिताक्ष तो सांगा नाक धरात्मजु भौमो भूति तो भूमिनंदन अंगारकोयमशापहार वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः एतानि क्वज नामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं यस्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभि न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषं ऋणमासु विनाशय भय क्लेश भयक्लेश नश्यू मम सर्वदा अतिवक्रदुरुराराध्य भोग मुक्तजिताम तुष्टो ददाशि रुष्टो हरसि हरसी तक्षा विरिंचिशक्र विष्णुना मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला, पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिद्वादशविश्लोकै यस्तौति च धरासुतम् महतीं श्रियमाप्नोति यपरो धनतोयवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकयः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च साङ्गानात्रपाकरः धरात्मजगुरो भौमो भूति दो भूमि नंदना अंगार को यमस्चेयवा सर्वरोगा पहार कहा उरुष्टे कर्ताप हरताचा सर्वकाम भलप्रदाह एतानि कुजनामानि नित्यम्य सदध्यापते रनम्ना जायते तस्य धनम्सी ग्रम वापुयां धी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् य स्तोत्रमङ्गारकश्यैतत् पठनीयं सदा नृभि न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषं ऋणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्येह्यपि नृत्यवहा भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि सां राज्यं रुष्टो हरसि तर्षणात् विरिञ्चिचक्रविष्णुना मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋण दारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवश वि श्लोकै यस्तौति च धरासुतं महतीं श्रियमाप्नोति यपरो धनतो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकयः सर्वकर्मविरोधकः लोहितो लोहि लोहिताक्ष साना पाक धरात्त्मजु भौमो भूति भूमिनंदन अंगारकोयमशापेकर्तापर्ता चर्वकामलप्रदा एक कुजना नित्यं श्रद्धया पठेत् रणं जायते तस्य धनं शीघ्रं वाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं यस्तोत्रमङ्गारकस्यैतत् पठनीयं सदा न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषं ऋणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्येह्यपनृत्यवहा भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराज्य भोगमुक्तजितात्मनः तुष्टो ददाशि साम्राज्यं वृष्टो हरसितक्षणात् विरिञ्चि चक्रविष्णुना मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादश श्लोकै यस्तौति च धरासुतं महतीं श्रियमाप्नोति यपरो धनतो यवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धन प्रद स्थिरासनो महाकय सर्वर्म विरोधक लोहिता लोहिताक्षा तो नृपा धरात्मजुदो भौमो भूति भूमिनंदन अंगारकोयमशापहार वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः एतानि क्वज नामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं यस्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभि न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषं ऋणमासु विनाशय प्रेण रोग आदि दारिध्यं ये चान्येह प्रनृत्य बहा भय क्लेश मनस्तापा नस्यन्तु मम सर्वदा अति वक्र भोग मुक्त चित्तात्मनः दृष्टो तो ददासि शाम राज्यं रुष्टो हर्षितक्षिलात् वेरिन्चि सकृ विष्णुना मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिद्वादश विश्लोकै यस्तौति च धरासुतम् महतीं श्रियमाप्नोति यपरो धनतो यवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकयः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च साङ्गानात्रपाकरः धरात्मजगुडो भौमो भूतितो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः पृष्टे कर्तापहर्ता च सर्वकामफलप्रदः एतानि क्वजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धी गर्भसम्भूतं समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं यस्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभि न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषं ऋणमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपि नृत्यवहा भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा भोगमुक्त भोगमुक्तजितात्मनः ददासि सां राज्ञष्टो हरसितणात् विरिञ्चि चक्रविष्णुना मनुष्याणां तु का कथा तेन त्वं सर्वसत्वेन ग्रहराजो महाबला पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः दारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवं द्वादश विश्लोकै यस्तौति च धरासुतं महतीं श्रियमाप्नोति यपरो धनतोयवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकयः सर्व कर्म विरोध कहा लोहितो लोहिताच्छस्चा सामगानं प्रपा करह धरात्मजा कुरुभवु भूतिदो भूमि नंदनां अंगार कोयमस्चेयवः सर्व रोगापहार कहा उरुष्टेकर्तापहरताचा सर्व काम एतानि क्वज नित्यं या श्रद्धया पठेत् रणं न जायते तस्य धनं शीघ्रमवाप्नुया धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं यस्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नतेसां न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषं ऋणमासु विनाशया ऋणरोगादिदारिद्र्यं ये चान्येह्यपि नृत्यवहा भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसितणात् विरिञ्चिषक्रविष्णुना मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋण दारिद्र्यदुःखेन शत्रूणां च भयात्ततः एवं द्वादश च धरासुतं महतिं श्रियमाप्नोति यपरो धनतो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकयः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सा धरात्मजः धरात्मजभुजो भौमो भूतितो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः एतानि क्वज नामानि नित्यं यास्तया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं यस्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभि न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभागा भगवन् भक्तवत्सला त्वां नमामि ममाशेषम् रणामासु विनाशय ऋण रोगादि नारिद्यम ये चानेह प्रत्यभ भय क्लेश मनस्तापा नस्यन्तु मम सर्वदा अति वक्र दुरार्ध्य भोग मुक्त चितात्मनः तुष्टो ददासि शान्ति रुष्टो हरसि तक्षिलात् विरिञ्चिचक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्वेन ग्रहराजो महाबला, पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्रदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादश ये स्तौती चरा सुत महतीियमानोति यूय